अथातो द्रवद्रव्यविज्ञानीयमध्यायं व्याख्यास्यामः। इति हस्माहुरात्रेयादयो महर्षयः। अथ तोयवर्गः। जीवनं तर्पणं हृद्यं। जीवनं तर्पणं हृद्यं। ह्लादिबुद्धिप्रबोधनं। ह्लादिबुद्धिप्रबोधनं। तन्वव्यक्तरसमृष्टं। तन्वव्यक्तरसमृष्टं। शीतं लघ्वमृतोपमं। शीतं लघ्वमृतोपमं। जीवनं तर्पणं हृद्यं ह्लादिबुद्धिप्रबोधनं। जीवनं तर्पणं हृद्यं ह्लादिबुद्धिप्रबोधनं। तन्वव्यक्तरसमृष्टं शीतं लघ्वमृतोपमं। तन्वव्यक्तरसमृष्टं शीतं लघ्वमृतोपमं। जीवनं तर्पणं हृद्यं ह्लादिबुद्धिप्रबोधनं। तन्वव्यक्तरसमृष्टं शीतं लघ्वमृतोपमं। जीवनं तर्पणं हृद्यं ह्लादिबुद्धिप्रबोधनं। तन्वव्यक्तरसमृष्टं शीतं लघ्वमृतोपमं। गङ्गाम्बुनभसो भ्रष्टं। गङ्गाम्बुनभसो भ्रष्टं। स्पृष्टं त्वर्केन्दुमारुतैः। स्पृष्टं त्वर्केन्दुमारुतैः। हिताहितत्वे तद्भूयः। हिताहितत्वे तद्भूयः। देशकालावपेक्षते। देशकालावपेक्षते। गङ्गाम्बुनभसो भ्रष्टं स्पृष्टं त्वर्केन्दुमारुतैः। गङ्गाम्बुनभसो भ्रष्टं स्पृष्टं त्वर्केन्दुमारुतैः। हिताहितत्वे तद्भूयो देशकालावपेक्षते। हिताहितत्वे तद्भूयो देशकालावपेक्षते। गङ्गाम्बुनभसो भ्रष्टं स्पृष्टं त्वर्केन्दुमारुतैः। हिताहितत्वे तद्भूयो देशकालावपेक्षते। गङ्गाम्बुनभसो भ्रष्टं स्पृष्टं त्वर्केन्दुमारुतैः। हिताहितत्वे तद्भूयो देशकालावपेक्षते। येनाभिवृष्टममलं। येनाभिवृष्टममलं। शाल्यन्नं राजते स्थितं। शाल्यन्नं राजते स्थितं। अक्लिन्नमविवर्णं च। अक्लिन्नमविवर्णं च। तत्पेयं गाङ्गमन्यथा। तत्पेयं गाङ्गमन्यथा। येनाभिवृष्टममलं शाल्यन्नं राजते स्थितं। येनाभिवृष्टममलं शाल्यन्नं राजते स्थितं। अक्लिन्नमविवर्णं च तत्पेयं गाङ्गमन्यथा। अक्लिन्नमविवर्णं च तत्पेयं गाङ्गमन्यथा। येनाभिवृष्टममलं शाल्यन्नं राजते स्थितं। अक्लिन्नमविवर्णं च तत्पेयं गाङ्गमन्यथा। येनाभिवृष्टममलं शाल्यन्नं राजते स्थितं। अक्लिन्नमविवर्णं च तत्पेयं गाङ्गमन्यथा। सामुद्रं तन्न पातव्यं। सामुद्रं तन्न पातव्यं। मासादाश्वयुजाद्विना। मासादाश्वयुजाद्विना। सामुद्रं तन्न पातव्यं। मासादाश्वयुजाद्विना। सामुद्रं तन्न पातव्यं। मासादाश्वयुजाद्विना। ऐन्द्रमम्बुसुपात्रस्थं। ऐन्द्रमम्बुसुपात्रस्थं। अविपन्नं सदा पिबेत्। अविपन्नं सदा पिबेत्। तदभावे च भूमिष्ठं। तदभावे च भूमिष्ठं। आन्तरिक्षानुकार्यत्। आन्तरिक्षानुकार्यत्। ऐन्द्रमम्बुसुपात्रस्थमविपन्नं सदा पिबेत्। ऐन्द्रमम्बुसुपात्रस्थमविपन्नं सदा पिबेत्। तदभावे च भूमिष्ठमान्तरिक्षानुकार्यत्। तदभावे च भूमिष्ठमान्तरिक्षानुकार्यत्। ऐन्द्रमम्बुसुपात्रस्थमविपन्नं सदा पिबेत्। तदभावे च भूमिष्ठमान्तरिक्षानुकार्यत्। ऐन्द्रमम्बुसुपात्रस्थमविपन्नं सदा पिबेत्। तदभावे च भूमिष्ठमान्तरिक्षानुकार्यत्। शुचिपृथ्वसितश्वेते। शुचिपृथ्वसितश्वेते। देशेर्कपवनाहतम्। देशेर्कपवनाहतम्। न पिबेत् पङ्कशैवाल। न पिबेत् पङ्कशैवाल। तृणपर्णविलास्तृतम्। तृणपर्णाविलास्तृतम्। शुचिपृथ्वसितश्वेते देशेर्कपवनाहतम्। शुचिपृथ्वसितश्वेते देशेर्कपवनाहतम्। न पिबेत् पङ्कशैवालतृणपर्णाविलास्तृतम्। न पिबेत् पङ्कशैवालतृणपर्णाविलास्तृतम्। शुचिपृथ्वसितश्वेते देशेर्कपवनाहतम्। न पिबेत् पङ्कशैवालतृणपर्णाविलास्तृतम्। शुचिपृथ्वसितश्वेते देशेर्कपवनाहतम्। न पिबेत् पङ्कशैवालतृणपर्णाविलास्तृतम्। सूर्येन्दुपवनादृष्टम्। सूर्येन्दुपवनादृष्टम्। अभिवृष्टं घनं गुरु। अभिवृष्टं घनं गुरु। फेनिलं जन्तुमत्तप्तम्। फेनिलं जन्तुमत्तप्तम्। दन्तग्राह्यतिशैत्यतः। दन्तग्राह्यतिशैत्यतः। सूर्येन्दुपवनादृष्टमभिवृष्टं घनं गुरु। सूर्येन्दुपवनादृष्टमभिवृष्टं घनं गुरु। फेनिलं जन्तुमत्तप्तं दन्तग्राह्यतिशैत्यतः। फेनिलं जन्तुमत्तप्तं दन्तग्राह्यतिशैत्यतः। सूर्येन्दुपवनादृष्टमभिवृष्टं घनं गुरु। फेनिलं जन्तुमत्तप्तं दन्तग्राह्यतिशैत्यतः। सूर्येन्दुपवनादृष्टमभिवृष्टं घनं गुरु। फेनिलं जन्तुमत्तप्तं दन्तग्राह्यतिशैत्यतः। अनार्तवं च यद्दिव्यम्। अनार्तवं च यद्दिव्यम्। आर्तवं प्रथमं च यत्। आर्तवं प्रथमं च यत्। लूतादितन्तुविन्मूत्र। लूतादितन्तुविन्मूत्र। विषसंश्लेषदूषितम्। विषसंश्लेषदूषितम्। अनार्तवं च यद्दिव्यमार्तवं प्रथमं च यत्। अनार्तवं च यद्दिव्यमार्तवं प्रथमं च यत्। लूतादितन्तुविन्मूत्रविषसंश्लेषदूषितम्। लूतादितन्तुविन्मूत्रविषसंश्लेषदूषितम्। अनार्तवं च यद्दिव्यमार्तवं प्रथमं च यत्। लूतादितन्तुविन्मूत्रविषसंश्लेषदूषितम्। अनार्तवं च यद्दिव्यमार्तवं प्रथमं च यत्। लूतादितन्तुविन्मूत्रविषसंश्लेषदूषितम्। पश्चिमोदधिगाः शीघ्र। पश्चिमोदधिगाः शीघ्र। वहायाश्चामलोदकाः। वहायाश्चामलोदकाः। पथ्या समासात्ता नद्यः। पथ्या समासात्ता नद्यः। विपरीतास्त्वतोऽन्यथा। विपरीतास्त्वतोऽन्यथा। पश्चिमोदधिगाः शीघ्रवहायाश्चामलोदकाः। पश्चिमोदधिगाः शीघ्रवहायाश्चामलोदकाः। पथ्या समासात्ता नद्यो विपरीतास्त्वतोऽन्यथा। पथ्या समासात्ता नद्यो विपरीतास्त्वतोऽन्यथा। पश्चिमोदधिगाः शीघ्रवहायाश्चामलोदकाः। पथ्या समासात्ता नद्यो विपरीतास्त्वतोऽन्यथा। पश्चिमोदधिगाः शीघ्रवहायाश्चामलोदकाः। पथ्या समासात्ता नद्यो विपरीतास्त्वतोऽन्यथा। उपलास्फालनाक्षेप। उपलास्फालनाक्षेप। विच्छेदैः खेदितोदकाः। विच्छेदैः खेदितोदकाः। हिमवन्मलयोद्भूताः। हिमवन्मलयोद्भूताः। पथ्यास्ता एव च स्थिराः। पथ्यास्ता एव च स्थिराः। उपलास्फालनाक्षेपविच्छेदैः खेदितोदकाः। उपलास्फालनाक्षेपविच्छेदैः खेदितोदकाः। हिमवन्मलयोद्भूताः पथ्यास्ता एव च स्थिराः। हिमवन्मलयोद्भूताः पथ्यास्ता एव च स्थिराः। उपलास्फालनाक्षेपविच्छेदैः खेदितोदकाः। हिमवन्मलयोद्भूताः पथ्यास्ता एव च स्थिराः। उपलास्फालनाक्षेपविच्छेदैः खेदितोदकाः। हिमवन्मलयोद्भूताः पथ्यास्ता एव च स्थिराः। कृमिश्लीपदहृत्कण्ठ कृमिश्लीपदहृत्कण्ठ शिरोरोगान् प्रकुर्वते। शिरोरोगान् प्रकुर्वते। कृमिश्लीपदहृत्कण्ठ शिरोरोगान् प्रकुर्वते। कृमिश्लीपदहृत्कण्ठ शिरोरोगान् प्रकुर्वते। प्राच्यावन्त्यपरान्तोत्थाः प्राच्यावन्त्यपरान्तोत्थाः दुर्नामानि महेन्द्रजाः। दुर्नामानि महेन्द्रजाः। उदरश्लीपदातङ्कान् उदरश्लीपदातङ्कान् सह्यविन्ध्योद्भवाः पुनः। सह्यविन्ध्योद्भवाः पुनः। प्राच्यावन्त्यपरान्तोत्था दुर्नामानि महेन्द्रजाः। प्राच्यावन्त्यपरान्तोत्था दुर्नामानि महेन्द्रजाः। उदरश्लीपदातङ्कान् सह्यविन्ध्योद्भवाः पुनः। उदरश्लीपदातङ्कान् सह्यविन्ध्योद्भवाः पुनः। प्राच्यावन्त्यपरान्तोत्था दुर्नामानि महेन्द्रजाः। उदरश्लीपदातङ्कान् सह्यविन्ध्योद्भवाः पुनः। प्राच्यावन्त्यपरान्तोत्था दुर्नामानि महेन्द्रजाः। उदरश्लीपदातङ्कान् सह्यविन्ध्योद्भवाः पुनः। कुष्ठपाण्डुशिरोरोगान् कुष्ठपाण्डुशिरोरोगान् दोषघ्न्यः पारियात्रजाः। दोषघ्न्यः पारियात्रजाः। बलपौरुषकारिण्यः बलपौरुषकारिण्यः सागराम्भस्त्रिदोषकृत्। सागराम्भस्त्रिदोषकृत्। कुष्ठपाण्डुशिरोरोगान् दोषघ्न्यः पारियात्रजाः। कुष्ठपाण्डुशिरोरोगान् दोषघ्न्यः पारियात्रजाः। बलपौरुषकारिण्यः सागराम्भस्त्रिदोषकृत्। बलपौरुषकारिण्यः सागराम्भस्त्रिदोषकृत्। कुष्ठपाण्डुशिरोरोगान् दोषघ्न्यः पारियात्रजाः। बलपौरुषकारिण्यः सागराम्भस्त्रिदोषकृत्। कुष्ठपाण्डुशिरोरोगान् दोषघ्न्यः पारियात्रजाः। बलपौरुषकारिण्यः सागराम्भस्त्रिदोषकृत्। विद्यात् कूपतडागादीन् विद्यात् कूपतडागादीन् जाङ्गलानूपशैलतः जाङ्गलानूपशैलतः नाम्बुपेयमशक्त्या वा नाम्बुपेयमशक्त्या वा स्वल्पमल्पाग्निगुल्मिभिः स्वल्पमल्पाग्निगुल्मिभिः। विद्यात् कूपतडागादीन् जाङ्गलानूपशैलतः विद्यात् कूपतडागादीन् जाङ्गलानूपशैलतः नाम्बुपेयमशक्त्या वा स्वल्पमल्पाग्निगुल्मिभिः नाम्बुपेयमशक्त्या वा स्वल्पमल्पाग्निगुल्मिभिः। विद्यात् कूपतडागादीन् जाङ्गलानूपशैलतः नाम्बुपेयमशक्त्या वा स्वल्पमल्पाग्निगुल्मिभिः। विद्यात् कूपतडागादीन् जाङ्गलानूपशैलतः नाम्बुपेयमशक्त्या वा स्वल्पमल्पाग्निगुल्मिभिः। पाण्डूदरातिसारार्षः पाण्डूदरातिसारार्षः ग्रहणीशोषशोथिभिः ग्रहणीशोषशोथिभिः। ऋते शरन्निदाघाभ्यां ऋते शरन्निदाघाभ्यां पिबेत् स्वस्थोऽपि चाल्पशः पिबेत् स्वस्थोऽपि चाल्पशः। पाण्डूदरातिसारार्षो ग्रहणीशोषशोथिभिः पाण्डूदरातिसारार्षो ग्रहणीशोषशोथिभिः। ऋते शरन्निदाघाभ्यां पिबेत् स्वस्थोऽपि चाल्पशः ऋते शरन्निदाघाभ्यां पिबेत् स्वस्थोऽपि चाल्पशः। पाण्डूदरातिसारार्षो ग्रहणीशोषशोथिभिः ऋते शरन्निदाघाभ्यां पिबेत् स्वस्थोऽपि चाल्पशः। पाण्डूदरातिसारार्षो ग्रहणीशोषशोथिभिः ऋते शरन्निदाघाभ्यां पिबेत् स्वस्थोऽपि चाल्पशः। समस्थूलकृशाभुक्त समस्थूलकृशाभुक्त। मध्यान्तप्रथमाम्बुपाः। मध्यान्तप्रथमाम्बुपाः। समस्थूलकृशाभुक्तमध्यान्तप्रथमाम्बुपाः। समस्थूलकृशाभुक्तमध्यान्तप्रथमाम्बुपाः। शीतं मदात्ययग्लानि। शीतं मदात्ययग्लानि। मूर्छा छर्दिश्रमभ्रमान्। मूर्छा छर्दिश्रमभ्रमान्। तृष्णोष्णदाह पित्तास्र। तृष्णोष्णदाह पित्तास्र। विषाण्यम्बुनियच्छति। विषाण्यम्बुनियच्छति। शीतं मदात्ययग्लानि मूर्छा छर्दिश्रमभ्रमान्। शीतं मदात्ययग्लानि मूर्छा छर्दिश्रमभ्रमान्। तृष्णोष्णदाह पित्तास्र विषाण्यम्बुनियच्छति। तृष्णोष्णदाह पित्तास्र विषाण्यम्बुनियच्छति। शीतं मदात्ययग्लानि मूर्छा छर्दिश्रमभ्रमान्। तृष्णोष्णदाह पित्तास्र विषाण्यम्बुनियच्छति। शीतं मदात्ययग्लानि मूर्छा छर्दिश्रमभ्रमान्। तृष्णोष्णदाह पित्तास्र विषाण्यम्बुनियच्छति। दीपनं पाचनं कण्ठ्यं। दीपनं पाचनं कण्ठ्यं। लघूष्णं बस्तिशोधनं। लघूष्णं बस्तिशोधनं। हिध्माध्मानानिलश्लेष्म। हिध्माध्मानानिलश्लेष्म। सद्यःशुद्धिनवज्वरे। सद्यःशुद्धिनवज्वरे। दीपनं पाचनं कण्ठ्यं लघूष्णं बस्तिशोधनं। दीपनं पाचनं कण्ठ्यं लघूष्णं बस्तिशोधनं। हिध्माध्मानानिलश्लेष्म सद्यःशुद्धिनवज्वरे। हिध्माध्मानानिलश्लेष्म सद्यःशुद्धिनवज्वरे। दीपनं पाचनं कण्ठ्यं लघूष्णं बस्तिशोधनं। हिध्माध्मानानिलश्लेष्म सद्यःशुद्धिनवज्वरे। दीपनं पाचनं कण्ठ्यं लघूष्णं बस्तिशोधनं। हिध्माध्मानानिलश्लेष्म सद्यःशुद्धिनवज्वरे। कासामपीनसश्वास। कासामपीनसश्वास। पार्श्वरुक्षु च शस्यते। पार्श्वरुक्षु च शस्यते। कासामपीनसश्वास पार्श्वरुक्षु च शस्यते। कासामपीनसश्वास पार्श्वरुक्षु च शस्यते। अनभिष्यन्दि लघु च। अनभिष्यन्दि लघु च। तोयं क्वथितशीतलम्। तोयं क्वथितशीतलम्। पित्तयुक्ते हितं दोषे। पित्तयुक्ते हितं दोषे। व्युषितं तत्त्रिदोषकृत। व्युषितं तत्त्रिदोषकृत। अनभिष्यन्दि लघु च तोयं क्वथितशीतलम्। अनभिष्यन्दि लघु च तोयं क्वथितशीतलम्। पित्तयुक्ते हितं दोषे व्युषितं तत्त्रिदोषकृत। पित्तयुक्ते हितं दोषे व्युषितं तत्त्रिदोषकृत। अनभिष्यन्दि लघु च तोयं क्वथितशीतलम्। पित्तयुक्ते हितं दोषे व्युषितं तत्त्रिदोषकृत। अनभिष्यन्दि लघु च तोयं क्वथितशीतलम्। पित्तयुक्ते हितं दोषे व्युषितं तत्त्रिदोषकृत। नारिकेलोदकं स्निग्धं। नारिकेलोदकं स्निग्धं। स्वादुवृष्यं हिमं लघु। स्वादुवृष्यं हिमं लघु। तृष्णापित्तानिलहरं। तृष्णापित्तानिलहरं। दीपनं बस्तिशोधनं। दीपनं बस्तिशोधनं। नारिकेलोदकं स्निग्धं स्वादुवृष्यं हिमं लघु। नारिकेलोदकं स्निग्धं स्वादुवृष्यं हिमं लघु। तृष्णापित्तानिलहरं दीपनं बस्तिशोधनं। तृष्णापित्तानिलहरं दीपनं बस्तिशोधनं। नारिकेलोदकं स्निग्धं स्वादुवृष्यं हिमं लघु। तृष्णापित्तानिलहरं दीपनं बस्तिशोधनं। नारिकेलोदकं स्निग्धं स्वादुवृष्यं हिमं लघु। तृष्णापित्तानिलहरं दीपनं बस्तिशोधनं। वर्षासु दिव्यनादेये। वर्षासु दिव्यनादेये। परं तोये वरावरे। परं तोये वरावरे। वर्षासु दिव्यनादे ये परं तोये वरावरे। वर्षासु दिव्यनादे ये परं तोये वरावरे इति तोयवर्गः। अथ क्षीरवर्गः। स्वादुपाकरसं स्निग्धम्। स्वादुपाकरसं स्निग्धम्। ओजस्यं धातुवर्धनम्। ओजस्यं धातुवर्धनम्। वातपित्तहरं वृष्यं। वातपित्तहरं वृष्यं। श्लेष्मलं गुरुशीतलं। श्लेष्मलं गुरुशीतलं। स्वादुपाकरसं स्निग्धम् ओजस्यं धातुवर्धनम्। स्वादुपाकरसं स्निग्धमोजस्यं धातुवर्धनम्। वातपित्तहरं वृष्यं श्लेष्मलं गुरुशीतलं। वातपित्तहरं वृष्यं श्लेष्मलं गुरुशीतलं। स्वादुपाकरसं स्निग्धमोजस्यं धातुवर्धनम्। वातपित्तहरं वृष्यं श्लेष्मलं गुरुशीतलं। स्वादुपाकरसं स्निग्धमोजस्यं धातुवर्धनम्। वातपित्तहरं वृष्यं श्लेष्मलं गुरुशीतलं। प्रायः पयोऽत्र गव्यं तु। प्रायः पयोऽत्र गव्यं तु। जीवनीयं रसायनं। जीवनीयं रसायनं। क्षतक्षीणहितं मेध्यं। क्षतक्षीणहितं मेध्यं। बल्यं स्तन्यकरं सरं। बल्यं स्तन्यकरं सरं। प्रायः पयोऽत्र गव्यं तु जीवनीयं रसायनं। प्रायः पयोऽत्र गव्यं तु जीवनीयं रसायनं। क्षतक्षीणहितं मेध्यं बल्यं स्तन्यकरं सरं। क्षतक्षीणहितं मेध्यं बल्यं स्तन्यकरं सरं। प्रायः पयोऽत्र गव्यं तु जीवनीयं रसायनं। क्षतक्षीणहितं मेध्यं बल्यं स्तन्यकरं सरं। प्रायः पयोऽत्र गव्यं तु जीवनीयं रसायनं। क्षतक्षीणहितं मेध्यं बल्यं स्तन्यकरं सरं। श्रमभ्रममदा लक्ष्मी। श्रमभ्रममदा लक्ष्मी। श्वासकासातितृक्षुधः। श्वासकासातितृक्षुधः। जीर्णज्वरं मूत्रकृच्छ्रं। जीर्णज्वरं मूत्रकृच्छ्रं। रक्तपित्तं च नाशयेत्। रक्तपित्तं च नाशयेत्। श्रमभ्रममदा लक्ष्मी श्वासकासातितृक्षुधः। श्रमभ्रममदा लक्ष्मी श्वासकासातितृक्षुधः। जीर्णज्वरं मूत्रकृच्छ्रं रक्तपित्तं च नाशयेत्। जीर्णज्वरं मूत्रकृच्छ्रं रक्तपित्तं च नाशयेत्। श्रमभ्रममदा लक्ष्मी श्वासकासातितृक्षुधः। जीर्णज्वरं मूत्रकृच्छ्रं रक्तपित्तं च नाशयेत्। श्रमभ्रममदा लक्ष्मी श्वासकासातितृक्षुधः। जीर्णज्वरं मूत्रकृच्छ्रं रक्तपित्तं च नाशयेत्। हितमत्यज्ञनिद्रेभ्यः। हितमत्यज्ञनिद्रेभ्यः। गरीयो माहिषं हिमम्। गरीयो माहिषं हिमम्। हितमत्यज्ञनिद्रेभ्यो गरीयो माहिषं हिमम्। हितमत्यज्ञनिद्रेभ्यो गरीयो माहिषं हिमम्। अल्पाम्बुपानव्यायाम। अल्पाम्बुपानव्यायाम। कटुतिक्ताशनैर्लघु। कटुतिक्ताशनैर्लघु। आजं शोषज्वरश्वास। आजं शोषज्वरश्वास। रक्तपित्तातिसारजित्। रक्तपित्तातिसारजित्। अल्पाम्बुपानव्यायाम कटुतिक्ताशनैर्लघु। अल्पाम्बुपानव्यायाम कटुतिक्ताशनैर्लघु। आजं शोषज्वरश्वास रक्तपित्तातिसारजित्। आजं शोषज्वरश्वास रक्तपित्तातिसारजित्। अल्पाम्बुपानव्यायाम कटुतिक्ताशनैर्लघु। आजं शोषज्वरश्वास रक्तपित्तातिसारजित्। अल्पाम्बुपानव्यायाम कटुतिक्ताशनैर्लघु। आजं शोषज्वरश्वासरक्तपित्तातिसारजित्। ईषद्रूक्षोष्णलवणम्। ईषद्रूक्षोष्णलवणम्। औष्ट्रकं दीपनं लघु। औष्ट्रकं दीपनं लघु। शस्तं वातकफानाः। शस्तं वातकफानाः। कृमिशोफोदरार्शसाम्। कृमिशोफोदरार्शसाम्। ईषद्रूक्षोष्णलवणमौष्ट्रकं दीपनं लघु। ईषद्रूक्षोष्णलवणमौष्ट्रकं दीपनं लघु। शस्तं वातकफानाः कृमिशोफोदरार्शसाम्। शस्तं वातकफानाः कृमिशोफोदरार्शसाम्। ईषद्रूक्षोष्णलवणमौष्ट्रकं दीपनं लघु। शस्तं वातकफानाः कृमिशोफोदरार्शसाम्। ईषद्रूक्षोष्णलवणमौष्ट्रकं दीपनं लघु। शस्तं वातकफानाः कृमिशोफोदरार्शसाम्। मानुषं वातपित्तासृक्। मानुषं वातपित्तासृक्। अभिघाताक्षिरोगजित्। अभिघाताक्षिरोगजित्। तर्पणाश्चोतनैर्नस्यैः। तर्पणाश्चोतनैर्नस्यैः। अहृद्यं तूष्णमाविकम्। अहृद्यं तूष्णमाविकम्। मानुषं वातपित्तासृगभिघाताक्षिरोगजित्। मानुषं वातपित्तासृगभिघाताक्षिरोगजित्। तर्पणाश्चोतनैर्नस्यैरहृद्यं तूष्णमाविकम्। तर्पणाश्चोतनैर्नस्यैरहृद्यं तूष्णमाविकम्। मानुषं वातपित्तासृगभिघाताक्षिरोगजित्। तर्पणाश्चोतनैर्नस्यैरहृद्यं तूष्णमाविकम्। मानुषं वातपित्तासृगभिघाताक्षिरोगजित्। तर्पणाश्चोतनैर्नस्यैरहृद्यं तूष्णमाविकम्। वातव्याधिहरं हिध्मा। वातव्याधिहरं हिध्मा। श्वासपित्तकफप्रदम्। श्वासपित्तकफप्रदम्। वातव्याधिहरं हिध्मा श्वासपित्तकफप्रदम्। वातव्याधिहरं हिध्मा श्वासपित्तकफप्रदम्। हस्तिन्यास्थैर्यकृद्बाढम्। हस्तिन्यास्थैर्यकृद्बाढम्। उष्णं त्वैकशफं लघु। उष्णं त्वैकशफं लघु। शाखावातहरं साम्ल। शाखावातहरं साम्ल। लवणं जडताकरम्। लवणं जडताकरम्। हस्तिन्यास्थैर्यकृद्बाढमुष्णं त्वैकशफं लघु। हस्तिन्यास्थैर्यकृद्बाढमुष्णं त्वैकशफं लघु। शाखावातहरं साम्ललवणं जडताकरम्। शाखावातहरं साम्ललवणं जडताकरम्। हस्तिन्यास्थैर्यकृद्बाढमुष्णं त्वैकशफं लघु। शाखावातहरं साम्ललवणं जडताकरम्। हस्तिन्यास्थैर्यकृद्बाढमुष्णं त्वैकशफं लघु। शाखावातहरं साम्ललवणं जडताकरम्। पयोभिष्यन्दिगुर्वामम्। पयोभिष्यन्दिगुर्वामम्। युक्त्याश्रितमतोऽन्यथा। युक्त्याश्रितमतोऽन्यथा। भवेद्गरीयोतिश्रुतम्। भवेद्गरीयोतिश्रुतम्। धारोष्णममृतोपमम्। धारोष्णममृतोपमम्। पयोभिष्यन्दिगुर्वामं युक्त्याश्रितमतोऽन्यथा। पयोभिष्यन्दिगुर्वामं युक्त्याश्रितमतोऽन्यथा। भवेद्गरीयोतिश्रुतं धारोष्णममृतोपमम्। भवेद्गरीयोतिश्रुतं धारोष्णममृतोपमम्। पयोभिष्यन्दिगुर्वामं युक्त्याश्रितमतोऽन्यथा। भवेद्गरीयोतिश्रुतं धारोष्णममृतोपमम्। पयोभिष्यन्दिगुर्वामं युक्त्याश्रितमतोऽन्यथा। भवेद्गरीयोतिश्रुतं धारोष्णममृतोपमम्। अम्लपाकरसंग्राहि। अम्लपाकरसंग्राहि। गुरूष्णं दधिवातजित्। गुरूष्णं दधिवातजित्। मेदः शुक्रबलश्लेष्म पित्तरक्ताग्निशोफकृत् अम्लपाकरसंग्राहि गुरूष्णं दधिवातजित् अम्लपाकरसंग्राहि गुरूष्णं दधिवातजित्। मेदः शुक्रबलश्लेष्म पित्तरक्ताग्निशोफकृत् मेदः शुक्रबलश्लेष्म पित्तरक्ताग्निशोफकृत् अम्लपाकरसंग्राहि गुरूष्णं दधिवातजित्। मेदः शुक्रबलश्लेष्म पित्तरक्ताग्निशोफकृत् अम्लपाकरसंग्राहि गुरूष्णं दधिवातजित्। मेदः शुक्रबलश्लेष्म पित्तरक्ताग्निशोफकृत्। रोचिष्णुषस्तमरुचौ शीतके विषमज्वरे पीनसे मूत्रकृच्छ्रे च रूक्षं तु ग्रहणीगदे रोचिष्णुषस्तमरुचौ शीतके विषमज्वरे रोचिष्णुषस्तमरुचौ शीतके विषमज्वरे पीनसे मूत्रकृच्छ्रे च रूक्षं तु ग्रहणीगदे पीनसे मूत्रकृच्छ्रे च रूक्षं तु ग्रहणीगदे। रोचिष्णुषस्तमरुचौ शीतके विषमज्वरे पीनसे मूत्रकृच्छ्रे च रूक्षं तु ग्रहणीगदे। रोचिष्णुषस्तमरुचौ शीतके विषमज्वरे पीनसे मूत्रकृच्छ्रे च रूक्षं तु ग्रहणीगदे। नैवाद्यान्निशि नैवोष्णं वसन्तोष्णशरत्सु न नामुद्गसूपं नाक्षौद्रं तन्नाघृतसितोपलम् नैवाद्यान्निशि नैवोष्णं वसन्तोष्णशरत्सु न नैवाद्यानिशि नैवोष्णं वसन्तोष्णशरत्सु न नामुद्गसूपं नाक्षौद्रं तन्नाघृतसितोपलम् नामुद्गसूपं नाक्षौद्रं तन्नाघृतसितोपलम्। नैवाद्यान्निशि नैवोष्णं वसन्तोष्णशरत्सु न नामुद्गसूपं नाक्षौद्रं तन्नाघृतसितोपलम् नैवाद्यानिशि नैवोष्णं वसन्तोष्णशरत्सु न नामुद्गसूपं नाक्षौद्रं तन्नाघृतसितोपलम्। न चानामलकं नापि नित्यं नो मन्दमन्यथा ज्वरासृक्पित्तवीसर्प कुष्ठपाण्डुभ्रमप्रदम्। न चानामलकं नापि नित्यं नो मन्दमन्यथा ज्वरासृक्पित्तवीसर्प कुष्ठपाण्डुभ्रमप्रदम् ज्वरासृक्पित्तवीसर्प कुष्ठपाण्डुभ्रमप्रदम्। न चानामलकं नापि नित्यं नो मन्दमन्यथा ज्वरासृक्पित्तवीसर्प कुष्ठपाण्डुभ्रमप्रदम्। न चानामलकं नापि नित्यं नो मन्दमन्यथा ज्वरासृक्पित्तवीसर्प कुष्ठपाण्डुभ्रमप्रदम्। तक्रं लघुकषायाम्लं दीपनं कफवातजित् शोफोदरार्षो ग्रहणी दोषमूत्रग्रहारुचिः तक्रं लघुकषायाम्लं दीपनं कफवातजित् तक्रं लघुकषायाम्लं दीपनं कफवातजित् शोफोदरार्षो ग्रहणी दोषमूत्रग्रहारुचिः। क्षोभोदराशो ग्रहणी दोषमूत्रग्रहारुचिः। तक्रं लघु कषायाम्लं दीपनं कफवातजित् क्षोभोदरार्शो ग्रहणी दोषमूत्रग्रहारुचिः। तक्रं लघु कषायाम्लं दीपनं कफवातजित् क्षोभोदरार्शो ग्रहणी दोषमूत्रग्रहारुचिः। प्लीहगुल्मघृतव्यापत् प्लीहगुल्मघृतव्यापत् गरपाण्ड्वामयाञ्जयेत् गरपाण्ड्वामयाञ्जयेत्। तद्वन्मस्तु सरं स्रोतः तद्वन्मस्तु सरं स्रोतः। शोधिविष्टं भजिल्लघु शोधिविष्टं भजिल्लघु। प्लीहगुल्मघृतव्यापद्गरपाण्ड्वामयाञ्जयेत् प्लीहगुल्मघृतव्यापद्गरपाण्ड्वामयाञ्जयेत्। तद्वन्मस्तु सरं स्रोतः शोधिविष्टं भजिल्लघु तद्वन्मस्तु सरं स्रोतः शोधिविष्टं भजिल्लघु। प्लीहगुल्मघृतव्यापद्गरपाण्ड्वामयाञ्जयेत् तद्वन्मस्तु सरं स्रोतः शोधिविष्टं भजिल्लघु। प्लीहगुल्मघृतव्यापद्गरपाण्ड्वामयाञ्जयेत् तद्वन्मस्तु सरं स्रोतः शोधिविष्टं भजिल्लघु। नवनीतं नवं वृष्यं नवनीतं नवं वृष्यं शीतं वर्णबलाग्निकृत शीतं वर्णबलाग्निकृत। सङ्ग्राहिवातपित्तास्रक् सङ्ग्राहिवातपित्तास्रक् क्षयार्षोर्दितकासजित् क्षयार्षोर्दितकासजित्। नवनीतं नवं वृष्यं शीतं वर्णबलाग्निकृत नवनीतं नवं वृष्यं शीतं वर्णबलाग्निकृत। सङ्ग्राहिवातपित्तास्रक् क्षयार्षोर्दितकासजित् सङ्ग्राहिवातपित्तास्रक् क्षयार्षोर्दितकासजित्। नवनीतं नवं वृष्यं शीतं वर्णबलाग्निकृत सङ्ग्राहिवातपित्तास्रक् क्षयार्षोर्दितकासजित्। नवनीतं नवं वृष्यं शीतं वर्णबलाग्निकृत सङ्ग्राहिवातपित्तास्रक् क्षयार्षोर्दितकासजित्। क्षीरोद्भवं तु सङ्ग्राहि क्षीरोद्भवं तु सङ्ग्राहि रक्तपित्ताक्षिरोगजित् रक्तपित्ताक्षिरोगजित्। क्षीरोद्भवं तु सङ्ग्राहि रक्तपित्ताक्षिरोगजित् क्षीरोद्भवं तु सङ्ग्राहि रक्तपित्ताक्षिरोगजित्। शस्तं धीस्मृतिमेधाग्नि शस्तं धीस्मृतिमेधाग्नि बलायुः शुक्रचक्षुषां बलायुः शुक्रचक्षुषां। बालवृद्धप्रजाकान्ति बालवृद्धप्रजाकान्ति सौकुमार्यस्वरार्थिनां सौकुमार्यस्वरार्थिनां। शस्तं धीस्मृतिमेधाग्नि बलायुः शुक्रचक्षुषां शस्तं धीस्मृतिमेधाग्नि बलायुः शुक्रचक्षुषां। बालवृद्धप्रजाकान्ति सौकुमार्यस्वरार्थिनां बालवृद्धप्रजाकान्ति सौकुमार्यस्वरार्थिनां। शस्तं धीस्मृतिमेधाग्नि बलायुः शुक्रचक्षुषां बालवृद्धप्रजाकान्ति सौकुमार्यस्वरार्थिनां। शस्तं धीस्मृतिमेधाग्नि बलायुः शुक्रचक्षुषां बालवृद्धप्रजाकान्ति सौकुमार्यस्वरार्थिनां। शतक्षीणपरीसर्प शतक्षीणपरीसर्प शस्त्राग्निक्लपितात्मनां शस्त्राग्निक्लपितात्मनां। वातपित्तविषोन्माद वातपित्तविषोन्माद शोषालक्ष्मीज्वरापहं शोषालक्ष्मीज्वरापहम्। शतक्षीणपरीसर्प शस्त्राग्निक्लपितात्मनां शतक्षीणपरीसर्प शस्त्राग्निक्लपितात्मनां। वातपित्तविषोन्माद शोषालक्ष्मीज्वरापहं वातपित्तविषोन्माद शोषालक्ष्मीज्वरापहम्। शतक्षीणपरीसर्प शस्त्राग्निक्लपितात्मनां वातपित्तविषोन्माद रक्षा लक्ष्मीज्वरापहम्। शतक्षीणपरीसर्पशस्त्राग्निक्लपितात्मनां वातपित्तविषोन्मादशोषा लक्ष्मीज्वरापहम्। स्नेहानामुत्तमं शीतम्। स्नेहानामुत्तमं शीतम्। वयसस्थापनं परम्। वयसस्थापनं परम्। सहस्रवीर्यं विधिभिः। सहस्रवीर्यं विधिभिः। शतं कर्म सहस्रकृत। शतं कर्म सहस्रकृत। स्नेहानामुत्तमं शीतं वयसस्थापनं परम्। स्नेहानामुत्तमं शीतं वयसस्थापनं परम्। सहस्रवीर्यं विधिभिर्घृतं कर्म सहस्रकृत। सहस्रवीर्यं विधिभिर्घृतं कर्म सहस्रकृत। स्नेहानामुत्तमं शीतं वयसस्थापनं परम्। सहस्रवीर्यं विधिभिर्घृतं कर्म सहस्रकृत। स्नेहानामुत्तमं शीतं वयसस्थापनं परम्। सहस्रवीर्यं विधिभिर्घृतं कर्म सहस्रकृत। मदापस्मारमूर्च्छाय। मदापस्मारमूर्च्छाय। शिरः कर्णाक्षियोनिजान्। शिरः कर्णाक्षियोनिजान्। पुराणं जयति व्याधीन्। पुराणं जयति व्याधीन्। व्रणशोधनरोपणम्। व्रणशोधनरोपणम्। मदापस्मारमूर्च्छाय शिरः कर्णाक्षियोनिजान्। मदापस्मारमूर्च्छाय शिरः कर्णाक्षियोनिजान्। पुराणं जयति व्याधीन् व्रणशोधनरोपणम्। पुराणं जयति व्याधीन् व्रणशोधनरोपणम्। मदापस्मारमूर्च्छाय शिरः कर्णाक्षियोनिजान्। पुराणं जयति व्याधीन् व्रणशोधनरोपणम्। मदापस्मारमूर्च्छाय शिरः कर्णाक्षियोनिजान्। पुराणं जयति व्याधीन् व्रणशोधनरोपणम्। वल्याः किलाटपीयूष। वल्याः किलाटपीयूष। कूर्चिकामोरणादयः। कूर्चिकामोरणादयः। शुक्रनिद्राकफकराः। शुक्रनिद्राकफकराः। विष्टम्भिगुरुदोषलाः। विष्टम्भिगुरुदोषलाः। वल्याः किलाटपीयूष कूर्चिकामोरणादयः। वल्याः किलाटपीयूष कूर्चिकामोरणादयः। शुक्रनिद्राकफकरा विष्टम्भिगुरुदोषला। शुक्रनिद्राकफकरा विष्टम्भिगुरुदोषलाः। वल्याः किलाटपीयूष कूर्चिकामोरणादयः। शुक्रनिद्राकफकरा विष्टम्भिगुरुदोषलाः। वल्याः किलाटपीयूष कूर्चिकामोरणादयः। शुक्रनिद्राकफकरा विष्टम्भिगुरुदोषलाः। गव्ये क्षीरघृते श्रेष्ठे। गव्ये क्षीरघृते श्रेष्ठे। निन्दिते चाविसम्भवे। निन्दिते चाविसम्भवे। गव्ये क्षीरघृते श्रेष्ठे। निन्दिते चाविसम्भवे। गव्ये क्षीरघृते श्रेष्ठे। निन्दिते चाविसम्भवे। इति क्षीरवर्गः। अथेक्षुवर्गः। इक्षोसरो गुरुस्निग्धः। इक्षोसरो गुरुस्निग्धः। ब्रह्मणः कफमूत्रकृत। ब्रह्मणः कफमूत्रकृत। वृष्यशीतोस्रपित्तघ्नः। वृष्यशीतोस्रपित्तघ्नः। स्वादुपाकरसो रसः। स्वादुपाकरसो रसः। इक्षोसरो गुरुस्निग्धो ब्रह्मणः कफमूत्रकृत। इक्षोसरो गुरुस्निग्धो ब्रह्मणः कफमूत्रकृत। वृष्यशीतोस्रपित्तघ्नः स्वादुपाकरसो रसः। वृष्यशीतोस्रपित्तघ्नः स्वादुपाकरसो रसः। इक्षोत्सरो गुरुस्निग्धो ब्रह्मणः कफमूत्रकृत। वृष्यशीतोस्रपित्तघ्नः स्वादुपाकरसो रसः। इक्षोसरो गुरुस्निग्धो बृंहणः कफमूत्रकृत्। वृष्यशीतोऽस्रपित्तघ्नः स्वादुपाकरसोरसः। सोऽग्रे सलवणो दन्तः। सोऽग्रे सलवणो दन्तः। पीडितः शर्करासमः। पीडितः शर्करासमः। सोऽग्रे सलवणो दन्तपीडितः शर्करासमः। सोऽग्रे सलवणो दन्तपीडितः शर्करासमः। मूलाग्रजन्तु जग्धादि। मूलाग्रजन्तु जग्धादि। पीडनान्मलसङ्करात्। पीडनान्मलसङ्करात्। किञ्चित् कालं विधृत्या च। किञ्चित् कालं विधृत्या च। विकृतिं याति यान्त्रिकः। विकृतिं याति यान्त्रिकः। मूलाग्रजन्तु जग्धादि पीडनान्मलसङ्करात्। मूलाग्रजन्तु जग्धादि पीडनान्मलसङ्करात्। किञ्चित् कालं विधृत्या च विकृतिं याति यान्त्रिकः। किञ्चित् कालं विधृत्या च विकृतिं याति यान्त्रिकः। मूलाग्रजन्तु जग्धादि पीडनान्मलसङ्करात्। किञ्चित् कालं विधृत्या च विकृतिं याति यान्त्रिकः। मूलाग्रजन्तु जग्धादि पीडनान्मलसङ्करात्। किञ्चित् कालं विधृत्या च विकृतिं याति यान्त्रिकः। विदाही गुरुविष्टम्भी। विदाही गुरुविष्टम्भी। तेनासौ तत्र पौण्ड्रकः। तेनासौ तत्र पौण्ड्रकः। विदाही गुरुविष्टम्भी। तेनासौ तत्र पौण्ड्रकः। विदाही गुरुविष्टम्भी। तेनासौ तत्र पौण्ड्रकः। शैत्यप्रसादमाधुर्यैः। शैत्यप्रसादमाधुर्यैः। वरस्तमनुवांशिकः। वरस्तमनुवांशिकः। शैत्यप्रसादमाधुर्यैर्वरस्तमनुवांशिकः। शैत्यप्रसादमाधुर्यैर्वरस्तमनुवांशिकः। शतपर्वककान्तार। शतपर्वककान्तार। नैपालाद्यास्ततः क्रमात्। नैपालाद्यास्ततः क्रमात्। सक्षाराः सकषायाश्च। सक्षाराः सकषायाश्च। सोष्णाः किञ्चिद्विदाहिनः। सोष्णाः किञ्चिद्विदाहिनः। शतपर्वककान्तार नैपालाद्यास्ततः क्रमात्। शतपर्वककान्तार नैपालाद्यास्ततः क्रमात्। सक्षाराः सकषायाश्च सोष्णाः किञ्चिद्विदाहिनः। सक्षाराः सकषायाश्च सोष्णाः किञ्चिद्विदाहिनः। शतपर्वककान्तार नैपालाद्यास्ततः क्रमात्। सक्षाराः सकषायाश्च सोष्णाः किञ्चिद्विदाहिनः। शतपर्वककान्तार नैपालाद्यास्ततः क्रमात्। सक्षाराः सकषायाश्च सोष्णाः किञ्चिद्विदाहिनः। हानितं गुर्वभिष्यन्ति। हानितं गुर्वभिष्यन्ति। चयकृन्मूत्रशोधनं। चयकृन्मूत्रशोधनं। हानितं गुर्वभिष्यन्ति चयकृन्मूत्रशोधनं। हानितं गुर्वभिष्यन्ति चयकृन्मूत्रशोधनं। नातिश्लेष्मकरोधौतः। नातिश्लेष्मकरोधौतः। सृष्टमूत्रशकृद्गुडः। सृष्टमूत्रशकृद्गुडः। प्रभूतकृमिमज्जासृक्। प्रभूतकृमिमज्जासृक्। मेदो मांसकफोपरः। मेदो मांसकफोपरः। नातिश्लेष्मकरोधौतः सृष्टमूत्रशकृद्गुडः। नातिश्लेष्मकरोधौतः सृष्टमूत्रशकृद्गुडः। प्रभूतकृमिमज्जासृङ्मेदो मांसकफोपरः। प्रभूतकृमिमज्जासृङ्मेदो मांसकफोपरः। नातिश्लेष्मकरोधौतः सृष्टमूत्रशकृद्गुडः। प्रभूतकृमिमज्जासृङ्मेदो मांसकफोपरः। नातिश्लेष्मकरोधौतः सृष्टमूत्रशकृद्गुडः। प्रभूतकृमिमज्जासृङ्मेदो मांसकफोपरः। हृद्यः पुराणः पथ्यश्च। हृद्यः पुराणः पथ्यश्च। नवश्लेष्माग्निसादकृत। नवश्लेष्माग्निसादकृत। हृद्यः पुराणः पथ्यश्च। पथ्यश्च नवश्लेष्माग्निसादकृत। हृद्यः पुराणः पथ्यश्च नवश्लेष्माग्निसादकृत। वृष्याः क्षीणक्षतहिताः। वृष्याः क्षीणक्षतहिताः। रक्तपित्तानिलापहाः। रक्तपित्तानिलापहाः। मत्स्यण्डिकाखण्डसिताः। मत्स्यण्डिकाखण्डसिताः। क्रमेण गुणवत्तमाः। क्रमेण गुणवत्तमाः। वृष्याः क्षीणक्षतहिता रक्तपित्तानिलापहाः। वृष्याः क्षीणक्षतहिता रक्तपित्तानिलापहाः। मत्स्यण्डिकाखण्डसिताः क्रमेण गुणवत्तमाः। मत्स्यण्डिकाखण्डसिताः क्रमेण गुणवत्तमाः। वृष्याः क्षीणक्षतहिता रक्तपित्तानिलापहाः। मत्स्यण्डिकाखण्डसिताः क्रमेण गुणवत्तमाः। वृष्याः क्षीणक्षतहिता रक्तपित्तानिलापहाः। मत्स्यण्डिकाखण्डसिताः क्रमेण गुणवत्तमाः। तद्गुणातिक्तमधुरा। तद्गुणातिक्तमधुरा। कषाया यासशर्करा। कषाया यासशर्करा। तद्गुणातिक्तमधुरा कषाया यासशर्करा। तद्गुणातिक्तमधुरा कषाया यासशर्करा। दाहतृच्छर्दिमूर्छासृक्। दाहतृच्छर्दिमूर्छासृक्। पित्तघ्न्यः सर्वशर्कराः। पित्तघ्न्यः सर्वशर्कराः। शर्करेक्षुविकाराणां। शर्करेक्षुविकाराणां। हानितं च वरावरे। हानितं च वरावरे। दाहतृच्छर्दिमूर्छासृक् पित्तघ्न्यः सर्वशर्कराः। दाहतृच्छर्दिमूर्छासृक् पित्तघ्न्यः सर्वशर्कराः। शर्करेक्षुविकाराणां हानितं च वरावरे। शर्करेक्षुविकाराणां हानितं च वरावरे। दाहतृच्छर्दिमूर्छासृक् पित्तघ्न्यः सर्वशर्कराः। शर्करेक्षुविकाराणां हानितं च वरावरे। दाहतृच्छर्दिमूर्छासृक् पित्तघ्न्यः सर्वशर्कराः। शर्करेक्षुविकाराणां हानितं च वरावरे। चक्षुष्यं छेदितृक्श्लेष्म। चक्षुष्यं छेदितृक्श्लेष्म। विषहिध्मास्रपित्तनुत। विषहिध्मास्रपित्तनुत। मेहकुष्ठकृमिच्छर्दि। मेहकुष्ठकृमिच्छर्दि। श्वासकासातिसारजित। श्वासकासातिसारजित। चक्षुष्यं छेदितृक्श्लेष्म विषहिध्मास्रपित्तनुत। चक्षुष्यं छेदितृक्श्लेष्म विषहिध्मास्रपित्तनुत। मेहकुष्ठकृमिच्छर्दि श्वासकासातिसारजित। मेहकुष्ठकृमिच्छर्दि श्वासकासातिसारजित। चक्षुष्यं छेदितृक्श्लेष्म विषहिध्मास्रपित्तनुत। मेहकुष्ठकृमिच्छर्दि श्वासकासातिसारजित। चक्षुष्यं छेदितृक्श्लेष्म विषहिध्मास्रपित्तनुत। मेहकुष्ठकृमिच्छर्दि श्वासकासातिसारजित। व्रणशोधनसन्धान। व्रणशोधनसन्धान। रोपणं वातलं मधु। रोपणं वातलं मधु। रूक्षं कषायमधुरं। रूक्षं कषायमधुरं। तत्तुल्या मधुशर्करा। तत्तुल्या मधुशर्करा। व्रणशोधनसन्धानरोपणं वातलं मधु। व्रणशोधनसन्धानरोपणं वातलं मधु। रूक्षं कषायमधुरं तत्तुल्या मधुशर्करा। रूक्षं कषायमधुरं तत्तुल्या मधुशर्करा। व्रणशोधनसन्धानरोपणं वातलं मधु। रूक्षं कषायमधुरं तत्तुल्या मधुशर्करा। व्रणशोधनसन्धानरोपणं वातलं मधु। रूक्षं कषायमधुरं तत्तुल्या मधुशर्करा। उष्णमुष्णार्तमुष्णे च। उष्णमुष्णार्तमुष्णे च युक्तं चोष्णैर्निहन्ति तत्। युक्तं चोष्णैर्निहन्ति तत्। उष्णमुष्णार्तमुष्णे च युक्तं चोष्णैर्निहन्ति तत्। उष्णमुष्णार्तमुष्णे च युक्तं चोष्णैर्निहन्ति तत्। प्रच्छर्दने निरूहे च। प्रच्छर्दने निरूहे च मधूष्णं न निवार्यते। मधूष्णं न निवार्यते। अलब्धपाकमाश्वेव। अलब्धपाकमाश्वेव तयोर्यस्मान्निवर्तते। तयोर्यस्मान्निवर्तते। प्रच्छर्दने निरूहे च मधूष्णं न निवार्यते। प्रच्छर्दने निरूहे च मधूष्णं न निवार्यते। अलब्धपाकमाश्वेव तयोर्यस्मान्निवर्तते। अलब्धपाकमाश्वेव तयोर्यस्मान्निवर्तते। प्रच्छर्दने निरूहे च मधूष्णं न निवार्यते। अलब्धपाकमाश्वेव तयोर्यस्मान्निवर्तते। प्रच्छर्दने निरूहे च मधूष्णं न निवार्यते। अलब्धपाकमाश्वेव तयोर्यस्मान्निवर्तते। इतीक्षुवर्गः। अथ तैलवर्गः। तैलं स्वयोनिवत्तत्र। तैलं स्वयोनिवत्तत्र। मुख्यं तीक्ष्णं व्यवायि च। मुख्यं तीक्ष्णं व्यवायि च। त्वग्दोषकृदचक्षुष्यं। त्वग्दोषकृदचक्षुष्यं। सूक्ष्मोष्णं कफकृन्न च। सूक्ष्मोष्णं कफकृन्न च। तैलं स्वयोनिवत्तत्र मुख्यं तीक्ष्णं व्यवायि च। तैलं स्वयोनिवत्तत्र मुख्यं तीक्ष्णं व्यवायि च। त्वग्दोषकृदचक्षुष्यं सूक्ष्मोष्णं कफकृन्न च। त्वग्दोषकृदचक्षुष्यं सूक्ष्मोष्णं कफकृन्न च। तैलं स्वयोनिवत्तत्र मुख्यं तीक्ष्णं व्यवायि च। त्वग्दोषकृदचक्षुष्यं सूक्ष्मोष्णं कफकृन्न च। तैलं स्वयोनिवत्तत्र मुख्यं तीक्ष्णं व्यवायि च। त्वग्दोषकृदचक्षुष्यं सूक्ष्मोष्णं कफकृन्न च। कृशानां बृंहणायालं। कृशानां बृंहणायालं। स्थूलानां कर्शनाय च। स्थूलानां कर्शनाय च। बद्धविट्कं कृमिघ्नं च। बद्धविट्कं कृमिघ्नं च। संस्कारात् सर्वरोगजित्। संस्कारात् सर्वरोगजित्। कृशानां बृंहणायालं स्थूलानां कर्शनाय च। कृशानां बृंहणायालं स्थूलानां कर्शनाय च। बद्धविट्कं कृमिघ्नं च। संस्कारात् सर्वरोगजित्। बद्धविट्कं कृमिघ्नं च। संस्कारात् सर्वरोगजित्। कृशानां बृंहणायालं स्थूलानां कर्शनाय च। बद्धविट्कं कृमिघ्नं च। संस्कारात् सर्वरोगजित्। कृशानां बृंहणायालं स्थूलानां कर्शनाय च। बद्धविट्कं कृमिघ्नं च। संस्कारात् सर्वरोगजित्। सतिक्तोषणमैरण्डं। सतिक्तोषणमैरण्डं। तैलं स्वादुसरं गुरु। तैलं स्वादुसरं गुरु। वर्ध्मगुल्मानिलकफान्। वर्ध्मगुल्मानिलकफान्। उदरं विषमज्वरम्। उदरं विषमज्वरम्। सतिक्तोषणमैरण्डं तैलं स्वादुसरं गुरु। सतिक्तोषणमैरण्डं तैलं स्वादुसरं गुरु। वर्ध्मगुल्मानिलकफानुदरं विषमज्वरम्। वर्ध्मगुल्मानिलकफानुदरं विषमज्वरम्। सतिक्तोषणमैरण्डं तैलं स्वादुसरं गुरु। वर्ध्मगुल्मानिलकफानुदरं विषमज्वरम्। सतिक्तोषणमैरण्डं तैलं स्वादुसरं गुरु। वर्ध्मगुल्मानिलकफानुदरं विषमज्वरम्। रुक्षोभौ च कटीगुह्य। रुक्षोभौ च कटीगुह्य। कोष्ठपृष्ठाश्रयौ जयेत्। कोष्ठपृष्ठाश्रयौ जयेत्। तीक्ष्णोष्णं पिच्छिलं विस्रम्। तीक्ष्णोष्णं पिच्छिलं विस्रम्। रक्तैरण्डोद्भवं त्वति। रक्तैरण्डोद्भवं। गमं प्रति। रुक्षोभौ च कटीगुह्यकोष्ठपृष्ठाश्रयौ जयेत्। रुक्षोभौ च कटीगुह्यकोष्ठपृष्ठाश्रयौ जयेत्। तीक्ष्णोष्णं पिच्छिलं विस्रं रक्तैरण्डोद्भवं त्वति। तीक्ष्णोष्णं पिच्छिलं विस्रं रक्तैरण्डोद्भवं त्वति। रुक्षोभौ च कटीगुह्यकोष्ठपृष्ठाश्रयौ जयेत्। तीक्ष्णोष्णं पिच्छिलं विस्रं रक्तैरण्डोद्भवं त्वति। रुक्षोभौ च कटीगुह्यकोष्ठपृष्ठाश्रयौ जयेत्। तीक्ष्णोष्णं पिच्छिलं विस्रं रक्तैरण्डोद्भवं त्वति। कटूष्णं सार्षपं तीक्ष्णं। कटूष्णं सार्षपं तीक्ष्णं। कफशुक्रानिलापहं। कफशुक्रानिलापहं। लघुपित्तास्रकृत्कोठ। लघुपित्तास्रकृत्कोठ। कुष्ठार्शो व्रणजन्तुचित्। कुष्ठार्शो व्रणजन्तुचित्। कटूष्णं सार्षपं तीक्ष्णं कफशुक्रानिलापहं। कटूष्णं सार्षपं तीक्ष्णं कफशुक्रानिलापहं। लघुपित्तास्रकृत्कोठ कुष्ठार्शो व्रणजन्तुचित्। लघुपित्तास्रकृत्कोठ कुष्ठार्शो व्रणजन्तुचित्। कटूष्णं सार्षपं तीक्ष्णं कफशुक्रानिलापहं। लघुपित्तास्रकृत्कोठ कुष्ठार्शो व्रणजन्तुचित्। कटूष्णं सार्षपं तीक्ष्णं कफशुक्रानिलापहं। लघुपित्तास्रकृत्कोठ कुष्ठार्शो व्रणजन्तुचित्। आक्षं स्वादुहिमं केश्यं। आक्षं स्वादुहिमं केश्यं। गुरुपित्तानिलापहं। गुरुपित्तानिलापहं। नात्युष्णं निम्बजं तिक्तं। नात्युष्णं निम्बजं तिक्तं। कृमिकुष्ठकफप्रणुत। कृमिकुष्ठकफप्रणुत। आक्षं स्वादुहिमं केश्यं गुरुपित्तानिलापहं। आक्षं स्वादुहिमं केश्यं गुरुपित्तानिलापहं। नात्युष्णं निम्बजं तिक्तं कृमिकुष्ठकफप्रणुत। नात्युष्णं निम्बजं तिक्तं कृमिकुष्ठकफप्रणुत। आक्षं स्वादुहिमं केश्यं गुरुपित्तानिलापहं। नात्युष्णं निम्बजं तिक्तं कृमिकुष्ठकफप्रणुत। आक्षं स्वादुहिमं केश्यं गुरुपित्तानिलापहं। नात्युष्णं निम्बजं तिक्तं कृमिकुष्ठकफप्रणुत। उमाकुसुम्भजं चोष्णं। उमाकुसुम्भजं चोष्णं। त्वग्दोषकफपित्तकृत। त्वग्दोषकफपित्तकृत। उमाकुसुम्भजं चोष्णं त्वग्दोषकफपित्तकृत। उमाकुसुम्भजं चोष्णं त्वग्दोषकफपित्तकृत। वसामज्जा च वातघ्नौ। वसामज्जा च वातघ्नौ। बलपित्तकफप्रदौ। बलपित्तकफप्रदौ। मांसानुगस्वरूपौ च। मांसानुगस्वरूपौ च। विद्यान्मेदोपिताविव। विद्यान्मेदोपिताविव। वसामज्जा च वातघ्नौ बलपित्तकफप्रदौ। वसामज्जा च वातघ्नौ बलपित्तकफप्रदौ। मांसानुगस्वरूपौ च विद्यान्मेदोपिताविव। मांसानुगस्वरूपौ च विद्यान्मेदोपिताविव। वसामज्जा च वातघ्नौ बलपित्तकफप्रदौ। मांसानुगस्वरूपौ च विद्यान्मेदोपिताविव। वसामज्जा च वातघ्नौ बलपित्तकफप्रदौ। मांसानुगस्वरूपौ च विद्यान्मेदोपिताविव। इति तैलवर्गः। अथ मद्यवर्गः। दीपनं रोचनं मद्यं। दीपनं रोचनं मद्यं। तीक्ष्णोष्णं तुष्टिपुष्टिदं। तीक्ष्णोष्णं तुष्टिपुष्टिदं। सस्वादुतिक्तकटुकं। सस्वादुतिक्तकटुकम्। अम्लपाकरसंसरम्। अम्लपाकरसंसरम्। दीपनं रोचनं मद्यं तीक्ष्णोष्णं तुष्टिपुष्टिदं। दीपनं रोचनं मद्यं तीक्ष्णोष्णं तुष्टिपुष्टिदं। सस्वादुतिक्तकटुकमम्लपाकरसंसरम्। सस्वादुतिक्तकटुकमम्लपाकरसंसरम्। दीपनं रोचनं मद्यं तीक्ष्णोष्णं तुष्टिपुष्टिदम्। सस्वादुतिक्तकटुकमम्लपाकरसंसरम्। दीपनं रोचनं मद्यं तीक्ष्णोष्णं तुष्टिपुष्टिदम्। सस्वादुतिक्तकटुकमम्लपाकरसंसरम्। सकषायं स्वरारोग्य। सकषायं स्वरारोग्य। प्रतिभावर्णकृल्लघु। प्रतिभावर्णकृल्लघु। नष्टनिद्रातिनिद्रेभ्यः। नष्टनिद्रातिनिद्रेभ्यः। हितं पित्तास्रदूषणम्। हितं पित्तास्रदूषणम्। सकषायं स्वरारोग्य प्रतिभावर्णकृल्लघु। सकषायं स्वरारोग्य प्रतिभावर्णकृल्लघु। नष्टनिद्रातिनिद्रेभ्यो हितं पित्तास्रदूषणम्। नष्टनिद्रातिनिद्रेभ्यो हितं पित्तास्रदूषणम्। सकषायं स्वरारोग्य प्रतिभावर्णकृल्लघु। नष्टनिद्रातिनिद्रेभ्यो हितं पित्तास्रदूषणम्। सकषायं स्वरारोग्य प्रतिभावर्णकृल्लघु। नष्टनिद्रातिनिद्रेभ्यो हितं पित्तास्रदूषणम्। कृशस्थूलहितं रूक्षं। कृशस्थूलहितं रूक्षं। सूक्ष्मं स्रोतो विशोधनं। सूक्ष्मं स्रोतो विशोधनं। वातश्लेष्महरं युक्त्या। वातश्लेष्महरं युक्त्या। पीतं विषवदन्यथा। पीतं विषवदन्यथा। कृशस्थूलहितं रूक्षं सूक्ष्मं स्रोतो विशोधनं। कृशस्थूलहितं रूक्षं सूक्ष्मं स्रोतो विशोधनं। वातश्लेष्महरं युक्त्या पीतं विषवदन्यथा। वातश्लेष्महरं युक्त्या पीतं विषवदन्यथा। कृशस्थूलहितं रूक्षं सूक्ष्मं स्रोतो विशोधनं। वातश्लेष्महरं युक्त्या पीतं विषवदन्यथा। कृशस्थूलहितं रूक्षं सूक्ष्मं स्रोतो विशोधनं। वातश्लेष्महरं युक्त्या पीतं विषवदन्यथा। गुरुतद्दोषजननं। गुरुतद्दोषजननं। नवं जीर्णमतोऽन्यथा। नवं जीर्णमतोऽन्यथा। गुरुतद्दोषजननं नवं जीर्णमतोऽन्यथा। गुरुतद्दोषजननं नवं जीर्णमतोऽन्यथा। पेयं नोष्णोपचारेण। पेयं नोष्णोपचारेण। न विरिक्तक्षुधातुरैः। न विरिक्तक्षुधातुरैः। नात्यर्थतीक्ष्णमृद्वल्प। नात्यर्थतीक्ष्णमृद्वल्प। संभारं कलुषं न च। संभारं कलुषं न च। पेयं नोष्णोपचारेण न विरिक्तक्षुधातुरैः। पेयं नोष्णोपचारेण न विरिक्तक्षुधातुरैः। नात्यर्थतीक्ष्णमृद्वल्पसंभारं कलुषं न च। नात्यर्थतीक्ष्णमृद्वल्पसंभारं कलुषं न च। पेयं नोष्णोपचारेण न विरिक्तक्षुधातुरैः। नात्यर्थतीक्ष्णमृद्वल्पसंभारं कलुषं न च। पेयं नोष्णोपचारेण न विरिक्तक्षुधातुरैः। नात्यर्थतीक्ष्णमृद्वल्पसंभारं कलुषं न च। गुल्मोदरार्शो ग्रहणी। गुल्मोदरार्शो ग्रहणी। शोषहृत्स्नेहनी गुरुः। शोषहृत्स्नेहनी गुरुः। सुरानिलघ्नी मेदोसृक्। सुरानिलघ्नी मेदोसृक्। स्तन्यमूत्रकफावः। स्तन्यमूत्रकफावः। गुल्मोदरार्शो ग्रहणी शोषहृत्स्नेहनी गुरुः। गुल्मोदरार्शो ग्रहणी शोषहृत्स्नेहनी गुरुः। सुरानिलघ्नी मेदोसृक् स्तन्यमूत्रकफावः। सुरानिलघ्नी मेदोसृक् स्तन्यमूत्रकफावः। गुल्मोदरार्शो ग्रहणी शोषहृत्स्नेहनी गुरुः। सुरानिलघ्नी मेदोसृक् स्तन्यमूत्रकफावः। गुल्मोदरार्शो ग्रहणी शोषहृत्स्नेहनी गुरुः। सुरानिलघ्नी मेदोऽसृक्स्तन्यमूत्रकफावहा। तद्गुणा वारुणी हृद्या। तद्गुणा वारुणी हृद्या। लघुस्तीक्ष्णा निहन्ति च। लघुस्तीक्ष्णा निहन्ति च। शूलकासवमिश्वास। शूलकासवमिश्वास। विबन्धाध्मानपीनसान्। विबन्धाध्मानपीनसान्। तद्गुणा वारुणी हृद्या लघुस्तीक्ष्णा निहन्ति च। तद्गुणा वारुणी हृद्या लघुस्तीक्ष्णा निहन्ति च। शूलकासवमिश्वास विबन्धाध्मानपीनसान्। शूलकासवमिश्वास विबन्धाध्मानपीनसान्। तद्गुणा वारुणी हृद्या लघुस्तीक्ष्णा निहन्ति च। शूलकासवमिश्वास विबन्धाध्मानपीनसान्। तद्गुणा वारुणी हृद्या लघुस्तीक्ष्णा निहन्ति च। शूलकासवमिश्वास विबन्धाध्मानपीनसान्। नातितीव्रमदा लघ्वी। नातितीव्रमदा लघ्वी। पथ्या बैभीतकी सुरा। पथ्या बैभीतकी सुरा। व्रणे पाण्ड्वामये कुष्ठे। व्रणे पाण्ड्वामये कुष्ठे। न चात्यर्थं विरुध्यते। न चात्यर्थं विरुध्यते। नातितीव्रमदा लघ्वी पथ्या बैभीतकी सुरा। नातितीव्रमदा लघ्वी पथ्या बैभीतकी सुरा। व्रणे पाण्ड्वामये कुष्ठे न चात्यर्थं विरुध्यते। व्रणे पाण्ड्वामये कुष्ठे न चात्यर्थं विरुध्यते। नातितीव्रमदा लघ्वी पथ्या बैभीतकी सुरा। व्रणे पाण्ड्वामये कुष्ठे न चात्यर्थं विरुध्यते। नातितीव्रमदा लघ्वी पथ्या बैभीतकी सुरा। व्रणे पाण्ड्वामये कुष्ठे न चात्यर्थं विरुध्यते। विष्टम्भिनी यवसुरा। विष्टम्भिनी यवसुरा। गुर्वी रूक्षा त्रिदोषला। गुर्वी रूक्षा त्रिदोषला। यथा द्रव्यगुणोरिष्टः। यथा द्रव्यगुणोरिष्टः। सर्वमद्यगुणाधिकः। सर्वमद्यगुणाधिकः। विष्टम्भिनी यवसुरा गुर्वी रूक्षा त्रिदोषला। विष्टम्भिनी यवसुरा गुर्वी रूक्षा त्रिदोषला। यथा द्रव्यगुणोरिष्टः सर्वमद्यगुणाधिकः। यथा द्रव्यगुणोरिष्टः सर्वमद्यगुणाधिकः। विष्टम्भिनी यवसुरा गुर्वी रूक्षा त्रिदोषला। यथा द्रव्यगुणोरिष्टः सर्वमद्यगुणाधिकः। विष्टम्भिनी यवसुरा गुर्वी रूक्षा त्रिदोषला। यथा द्रव्यगुणोरिष्टः सर्वमद्यगुणाधिकः। ग्रहणी पाण्डुकुष्ठार्षः। ग्रहणी पाण्डुकुष्ठार्षः। शोफशोषोदरज्वरान्। शोफशोषोदरज्वरान्। हन्ति गुल्मकृमिप्लीह्नः। हन्ति गुल्मकृमिप्लीह्नः। कषायकटुवातलः। कषायकटुवातलः। ग्रहणी पाण्डुकुष्ठार्षः शोफशोषोदरज्वरान्। ग्रहणी पाण्डुकुष्ठार्षः शोफशोषोदरज्वरान्। हन्ति गुल्मकृमिप्लीह्नः कषायकटुवातलः। हन्ति गुल्मकृमिप्लीह्नः कषायकटुवातलः। ग्रहणी पाण्डुकुष्ठार्षः शोफशोषोदरज्वरान्। हन्ति गुल्मकृमिप्लीह्नः कषायकटुवातलः। ग्रहणी पाण्डुकुष्ठार्षः शोफशोषोदरज्वरान्। हन्ति गुल्मकृमिप्लीह्नः कषायकटुवातलः। मार्द्वीकं लेखनं हृद्यं। मार्द्वीकं लेखनं हृद्यं। नात्युष्णं मधुरं सरं। नात्युष्णं मधुरं सरम्। अल्पपित्तानिलं पाण्डु। अल्पपित्तानिलं पाण्डु। मेहार्षः कृमिनाशनम्। मेहार्षः कृमिनाशनम्। मार्द्वीकं लेखनं हृद्यं नात्युष्णं मधुरं सरम्। मार्द्वीकं लेखनं हृद्यं नात्युष्णं मधुरं सरम्। अल्पपित्तानिलं पाण्डुमेहार्षः कृमिनाशनम्। अल्पपित्तानिलं पाण्डुमेहार्षः कृमिनाशनम्। मार्द्वीकं लेखनं हृद्यं नात्युष्णं मधुरं सरम्। अल्पपित्तानिलं पाण्डुमेहार्षः कृमिनाशनम्। मार्द्वीकं लेखनं हृद्यं नात्युष्णं मधुरं सरम्। अल्पपित्तानिलं पाण्डुमेहार्षः कृमिनाशनम्। सृष्टमूत्रशकृद्वातः। सृष्टमूत्रशकृद्वातः। गौडस्तर्पणदीपनः। गौडस्तर्पणदीपनः। सृष्टमूत्रशकृद्वातो गौडस्तर्पणदीपनः। सृष्टमूत्रशकृद्वातो गौडस्तर्पणदीपनः। वातपित्तकरः सीधुः। वातपित्तकरः सीधुः। स्नेहश्लेष्मविकारः। स्नेहश्लेष्मविकारः। मेदःशोफोदरार्शोघ्नः। मेदःशोफोदरार्शोघ्नः। तत्र पक्वरसो वरः। तत्र पक्वरसो वरः। वातपित्तकरः सीधुः स्नेहश्लेष्मविकारः। वातपित्तकरः सीधुः स्नेहश्लेष्मविकारः। मेदःशोफोदरार्शोघ्नस्तत्र पक्वरसो वरः। मेदःशोफोदरार्शोघ्नस्तत्र पक्वरसो वरः। वातपित्तकरः सीधुः स्नेहश्लेष्मविकारः। मेदःशोफोदरार्शोघ्नस्तत्र पक्वरसो वरः। वातपित्तकरः सीधुः स्नेहश्लेष्मविकारः। मेदःशोफोदरार्शोघ्नस्तत्र पक्वरसो वरः। छेदी मध्वासवस्तीक्ष्णः। छेदी मध्वासवस्तीक्ष्णः। मेहपीनसकासजित्। मेहपीनसकासजित्। रक्तपित्तकफोत्क्लेदि। रक्तपित्तकफोत्क्लेदि। शुक्तं वातानुलोमनम्। शुक्तं वातानुलोमनम्। छेदी मध्वासवस्तीक्ष्णो मेहपीनसकासजित्। छेदी मध्वासवस्तीक्ष्णो मेहपीनसकासजित्। रक्तपित्तकफोत्क्लेदि शुक्तं वातानुलोमनम्। रक्तपित्तकफोत्क्लेदि शुक्तं वातानुलोमनम्। छेदी मध्वासवस्तीक्ष्णो मेहपीनसकासजित्। रक्तपित्तकफोत्क्लेदि शुक्तं वातानुलोमनम्। छेदी मध्वासवस्तीक्ष्णो मेहपीनसकासजित्। रक्तपित्तकफोत्क्लेदि शुक्तं वातानुलोमनम्। भृशोष्णतीक्ष्णरूक्षाम्लं। भृशोष्णतीक्ष्णरूक्षाम्लं। हृद्यं रुचिकरं सरम्। हृद्यं रुचिकरं सरम्। दीपनं शिशिरस्पर्शं। दीपनं शिशिरस्पर्शं। पाण्डुदृक्कृमिनाशनम्। पाण्डुदृक्कृमिनाशनम्। भृशोष्णतीक्ष्णरूक्षाम्लं हृद्यं रुचिकरं सरम्। भृशोष्णतीक्ष्णरूक्षाम्लं हृद्यं रुचिकरं सरम्। दीपनं शिशिरस्पर्शं पाण्डुदृक्कृमिनाशनम्। दीपनं शिशिरस्पर्शं पाण्डुदृक्कृमिनाशनम्। भृशोष्णतीक्ष्णरूक्षाम्लं हृद्यं रुचिकरं सरम्। दीपनं शिशिरस्पर्शं पाण्डुदृक्कृमिनाशनम्। भृशोष्णतीक्ष्णरूक्षाम्लं हृद्यं रुचिकरं सरम्। दीपनं शिशिरस्पर्शं पाण्डुदृक्कृमिनाशनम्। गुडेक्षुमध्यमार्द्वीक। गुडेक्षुमध्यमार्द्वीक। शुक्तं लघु यथोत्तरम्। शुक्तं लघु यथोत्तरम्। कन्दमूलफलाद्यं च। कन्दमूलफलाद्यं च। तद्वद्विद्यात् तदा सुतम्। तद्वद्विद्यात् तदा सुतम्। गुडेक्षुमध्यमार्द्वीकशुक्तं लघु यथोत्तरम्। गुडेक्षुमध्यमार्द्वीकशुक्तं लघु यथोत्तरम्। कन्दमूलफलाद्यं च तद्वद्विद्यात् तदा सुतम्। कन्दमूलफलाद्यं च तद्वद्विद्यात् तदा सुतम्। गुडेक्षुमध्यमार्द्वीकशुक्तं लघु यथोत्तरम्। कन्दमूलफलाद्यं च तद्वद्विद्यात् तदा सुतम्। गुडेक्षुमध्यमार्द्वीकशुक्तं लघु यथोत्तरम्। कन्दमूलफलाद्यं च तद्वद्विद्यात् तदा सुतम्। शाण्डाकी चासुतं चान्यत्। शाण्डाकी चासुतं चान्यत्। कालाम्लं रोचनं लघु। कालाम्लं रोचनं लघु। शाण्डाकी चासुतं चान्यत् कालाम्लं रोचनं लघु। शाण्डाकी चासुतं चान्यत् कालाम्लं रोचनं लघु। धान्याम्लं भेदि तीक्ष्णोष्णं। धान्याम्लं भेदि तीक्ष्णोष्णं। पित्तकृत्स्पर्शशीतलं। पित्तकृत्स्पर्शशीतलं। श्रमक्लमहरं रुच्यं। श्रमक्लमहरं रुच्यं। दीपनं बस्तिशूलनुत। दीपनं बस्तिशूलनुत। धान्याम्लं भेदि तीक्ष्णोष्णं पित्तकृत्स्पर्शशीतलं। धान्याम्लं भेदि तीक्ष्णोष्णं पित्तकृत्स्पर्शशीतलं। श्रमक्लमहरं रुच्यं दीपनं बस्तिशूलनुत। श्रमक्लमहरं रुच्यं दीपनं बस्तिशूलनुत। धान्याम्लं भेदि तीक्ष्णोष्णं पित्तकृत्स्पर्शशीतलं। श्रमक्लमहरं रुच्यं दीपनं बस्तिशूलनुत। धान्याम्लं भेदि तीक्ष्णोष्णं पित्तकृत्स्पर्शशीतलं। श्रमक्लमहरं रुच्यं दीपनं बस्तिशूलनुत। शस्तमास्थापने हृद्यं। शस्तमास्थापने हृद्यं। लघुवातकफापहं। लघुवातकफापहम्। एभिरेव गुणैर्युक्ते। एभिरेव गुणैर्युक्ते। सौवीरकतुषोदके। सौवीरकतुषोदके। शस्तमास्थापने हृद्यं लघुवातकफापहम्। शस्तमास्थापने हृद्यं लघुवातकफापहम्। एभिरेव गुणैर्युक्ते सौवीरकतुषोदके। एभिरेव गुणैर्युक्ते सौवीरकतुषोदके। शस्तमास्थापने हृद्यं लघुवातकफापहम्। एभिरेव गुणैर्युक्ते सौवीरकतुषोदके। शस्तमास्थापने हृद्यं लघुवातकफापहम्। एभिरेव गुणैर्युक्ते सौवीरकतुषोदके। कृमिहृद्रोगगुल्मार्षः। कृमिहृद्रोगगुल्मार्षः। पाण्डुरोगनिबर्हणे। पाण्डुरोगनिबर्हणे। ते क्रमाद्वितुषैर्विद्यात्। ते क्रमाद्विशुषैर्विद्यात्। सतुषैश्च यवैः कृते। सतुषैश्च यवैः कृते। कृमिहृद्रोगगुल्मार्षः पाण्डुरोगनिबर्हणे। कृमिहृद्रोगगुल्मार्षः पाण्डुरोगनिबर्हणे। ते क्रमाद्वितुषैर्विद्यात् सतुषैश्च यवैः कृते। ते क्रमाद्वितुषैर्विद्यात् सतुषैश्च यवैः कृते। कृमिहृद्रोगगुल्मार्षः पाण्डुरोगनिबर्हणे। ते क्रमाद्वितुषैर्विद्यात् सतुषैश्च यवैः कृते। कृमिहृद्रोगगुल्मार्षः पाण्डुरोगनिबर्हणे। ते क्रमाद्वितुषैर्विद्यात् सतुषैश्च यवैः कृते। मूत्रं गोजाविमहिषी। मूत्रं गोजाविमहिषी। गजाश्वोष्ट्रखरोद्भवम्। गजाश्वोष्ट्रखरोद्भवम्। पित्तलं रूक्षतीक्ष्णोष्णं। पित्तलं रूक्षतीक्ष्णोष्णं। लवणानुरसं कटु। लवणानुरसं कटु। मूत्रं गोजाविमहिषी गजाश्वोष्ट्रखरोद्भवम्। मूत्रं गोजाविमहिषी गजाश्वोष्ट्रखरोद्भवम्। पित्तलं रूक्षतीक्ष्णोष्णं लवणानुरसं कटु। पित्तलं रूक्षतीक्ष्णोष्णं लवणानुरसं कटु। मूत्रं गोजाविमहिषी गजाश्वोष्ट्रखरोद्भवम्। पित्तलं रूक्षतीक्ष्णोष्णं लवणानुरसं कटु। मूत्रं गोजाविमहिषी गजाश्वोष्ट्रखरोद्भवम्। पित्तलं रूक्षतीक्ष्णोष्णं लवणानुरसं कटु। कृमिशोफोदरानाः। कृमिशोफोदरानाः। शूलपाण्डुकफानिलान्। शूलपाण्डुकफानिलान्। गुल्मारुचिविषश्वित्र। गुल्मारुचिविषश्वित्र। कुष्ठार्शांसि जयेल्लघु। कुष्ठार्शांसि जयेल्लघु। कृमिशोफोदरानाः शूलपाण्डुकफानिलान्। कृमिशोफोदरानाः शूलपाण्डुकफानिलान्। गुल्मारुचिविषश्वित्र कुष्ठार्शांसि जयेल्लघु। गुल्मारुचिविषश्वित्रकुष्ठाशांसि जयेल्लघु। क्लमिशोफोदरानाः शूलपाण्डुकफानिलान् गुल्मारुचिविषश्वित्रकुष्ठाशांसि जयेल्लघु। क्रिमिशोफोदरानाः शूलपाण्डुकफानिलान् गुल्मारुचिविषश्वित्रकुष्ठाशांसि जयेल्लघु। तोयक्षीरेक्षुतैलानां तोयक्षीरेक्षुतैलानां वर्गैर्मद्यस्य च क्रमात् वर्गैर्मद्यस्य च क्रमात्। इति द्रवैकदेशोऽयं इति द्रवैकदेशोऽयं यथा स्थूलमुदाहृतः यथा स्थूलमुदाहृतः। तोयक्षीरेक्षुतैलानां वर्गैर्मद्यस्य च क्रमात् तोयक्षीरेक्षुतैलानां वर्गैर्मद्यस्य च क्रमात्। इति द्रवैकदेशोऽयं यथा स्थूलमुदाहृतः इति द्रवैकदेशोऽयं यथा स्थूलमुदाहृतः। तोयक्षीरेक्षुतैलानां वर्गैर्मद्यस्य च क्रमात् इति द्रवैकदेशोऽयं यथा स्थूलमुदाहृतः। तोयक्षीरेक्षुतैलानां वर्गैर्मद्यस्य च क्रमात् इति द्रवैकदेशोऽयं यथा स्थूलमुदाहृतः। इति श्रीवैद्यपतिसिंहगुप्तसूनुश्रीमद्वाग्भटविरचितायाम् अष्टाङ्गहृदयसंहितायां सूत्रस्थाने द्रवद्रव्यविज्ञानीयो नाम पञ्चमोऽध्यायः।